a man who is really into action, who has stopped the rice smuggling by personally in a film style going to the dock and holding those and saving almost 1,320 rice smuggling in Andhra Pradesh, and he is called an Apad Bandhava for poor. And when there was a Laddu issue in Tirupati, Honorable Pawan Kalyanji had 11 days of fasting, that is Paryasishta Diksha. He is the one and the only one who stands for Sanatana Dharma and Bhagavad Gita propagation. With proud pleasure, ladies and gentlemen, I present before you Pawan Kalyanji. And we have one of the very young and dynamic leader, Mr. Mita Vamshi Krishna, former BJP Yuva Morcha of state of Andhra Pradesh with us, and our own beloved अस्मिन् समारोप समारंभे पवन कल्याण महोदयः आगत्य कल्याणोत्सवं करोति। अतः कल्याणोत्सवः मंगलोत्सवः। मंगलोत्सवार्थं कल्याणपुरुषः आन्ध्रप्रदेशात् आगतः इति अयं गीतोत्सवः अत्यन्तं सम्पूर्णः अर्थपूर्णः इति वयं भावयामः। अस्माकं श्रीकृष्णः पवनप्रतिष्ठितः कृष्णः। श्रीमध्वाचार्याः वायु अवताराः। श्रीमध्वाचार्याः वायु अवताररूपेण तृतीय अवताररूपेण भूमौ आगत्य द्वारकातः श्रीकृष्णं स्वीकृत्य अत्र प्रतिष्ठां कृतवन्तः। अतः उडुपी श्रीकृष्णः पवनप्रतिष्ठितः श्रीकृष्णः। तादृश पवनप्रतिष्ठित श्रीकृष्ण दर्शनार्थम् अस्माकं गीतोत्सव समारोप समारंभार्थं पवनकल्याण आगमेन अयं विश्वकल्याणम् आसीत् इति वयं भावयामः। श्रीकृष्णः यत्र यत्र भक्तः वर्तते तत्र भक्तम् आकर्षणं कृत्वा अनुग्रहं करोति। कृष्णस्य अर्थ एव आकर्षणम् इति। कर्षति इति कृष्णः। कृष्णः सर्वान् भक्तान् आकर्षति। अतः अस्माकं कृष्णः आन्ध्रप्रदेशस्थ पवनकल्याणस्य आकर्षणं कृत्वा अत्र समाहूय अनुग्रहं कृतवान्। ये ये सनातनधर्मरक्षणार्थं विशेषसेवां कुर्वन्ति श्रीकृष्णः तेषाम् इन्विटेशन् प्रेषयति, आगच्छतु इति। अस्माकं नरेन्द्रमोदी महोदयः सनातनधर्मरक्षणार्थं भगवद्गीतारक्षणार्थं विशेषकार्यं करोति। अतः नरेन्द्रमहोदयस्य इन्विटेशन् श्रीकृष्णेन दत्तम्। एवं पवनकल्याणमहोदयश्च सनातनधर्मरक्षणार्थं हिन्दूधर्मरक्षणार्थं विशेषकार्यं विशेषप्रयत्नं करोति। अतः श्रीकृष्णः तस्यापि इन्विटेशनम् आमन्त्रणं दत्तवान्। तम् आहूय विशेष अनुग्रहं कृतवान्। भगवद्गीता उत्सव समारोप समारंभे भगवद्गीता सन्देशः न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति। कृष्णः वदति कल्याणकर्ता सर्वदा वर्धते, तस्य कापि हानिः नास्ति। न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति इति भगवद्गीतायाः सन्देशः। तस्य दृष्टान्तः पवनकल्याणः। सः कल्याणकृत् वर्तते, एवं प्रतिदिनं वर्धते च। तस्य जनप्रियता प्रतिदिनं वर्धते। अतः गीता आशय प्रतिमूर्तिः अस्माकं पवनकल्याणमहोदयः अत्र आगतः इति महान् सन्तोषः। अस्मिन् सन्दर्भे तिरुपति देवालयस्य प्रतिनिधयः एवं विश्वसंस्था कृष्णसंस्था इस्कान् संस्थायाश्च प्रतिनिधयः आगत्य एतादृश विश्वगीता समारम्भम् अत्यन्तम् अर्थपूर्णं कृतवन्तः। तेषां सर्वेषाम् अभिनन्दनम्
अस्मिन् सन्दर्भे वयं कुर्मः। भगवद्गीता सन्देशप्रसारार्थम् अयं कार्यक्रमः सार्थकः इति अस्माकम् आशयः वर्तते। भगवद्गीता यदि किञ्चित् अधीता तेन सर्वमपि ज्ञानं प्राप्तं भवति। श्रीमध्वाचार्याः वदन्ति, यदि भगवद्गीता अधीता किमन्यैः शास्त्रविस्तरैः। भगवद्गीता अध्ययनेन सर्वशास्त्र अध्ययनं भवति इति। तादृशगीता उपदेशः अस्मिन् काले अत्यन्तम् आवश्यकः वर्तते। अस्मिन् जगति महती समस्या टेन्शन् समस्या वर्तते। टेन्शन् प्रतिदिनं वर्धते। जनानां मनसि प्रतिदिनं टेन्शन् वर्तते। मोबैल् आगमनार्थं टेन्शन् द्विगुणम् आसीत्, डबल् आसीत्। सर्वजनानां टेन्शन् प्रतिदिनं वर्धते। तस्य सूक्तपरिहारः भगवद्गीता अध्ययनं। यदि भगवद्गीता अध्ययनं भवति टेन्शन् गच्छति। अतः अस्मिन् टेन्शन् युगे भगवद्गीतायाः आवश्यकता अत्यन्तं वर्तते। भगवद्गीता सर्वजनानाम् उपयोगिनी वर्तते। सर्वविश्वस्तजनानां भगवद्गीता अत्यन्तम् आवश्यकी वर्तते। भगवद्गीता न मतीयग्रन्थ, न हिन्दूमतीयग्रन्थ। भगवद्गीता सर्वसन्मतिग्रन्थ, सर्वजनानां सन्मतिं ददाति। अतः तादृशभगवद्गीता प्रचारः अत्यन्तम् आवश्यकः इति कारणेन अस्माकं पर्यायनिमित्तेन गीताप्रचारं बृहद्रूपेण कृतं वर्तते। तादृशप्रचार भगवद्गीता प्रचारसमये एतादृशसमारोपसमारम्भे विश्वप्रतिनिधयः सर्वेपि आगताः। तेषां सर्वेषाम् अपि हार्दम् अभिनन्दनम् अस्मिन् सन्दर्भे अस्माभिः क्रियते। विशेषतः उपमुख्यमन्त्री, आन्ध्रप्रदेशस्य उपमुख्यमन्त्री श्रीनिवासस्य प्रतिनिधिरूपेण अत्र आगतः इति अस्माभिः चिन्त्यते। तिरुपति श्रीनिवासः, सः न केवलं श्रीनिवासः परन्तु सः वेङ्कटकृष्णः, कृष्ण एव श्रीनिवासरूपेण तिरुपतिमध्ये वर्तते। तादृश आन्ध्रप्रदेशात् उपमुख्यमन्त्री यथा उपेन्द्रः वर्तते तद्वत् उपमुख्यमन्त्री अत्र आगत्य एतादृशसमारम्भे भागम् ऊढवान्। सः अन्यश्च सः कृष्णदेवराय वंशस्थः। अस्माकं विजयनगर कृष्णदेवराय महाराजा यः आसीत् तस्य वंशस्थः अस्माकं पवनकल्याणमहोदयः। अतः कृष्ण अनुग्रहस्य विशेषभाजनं पात्रम् इति वयं भावयामः। अस्मिन् सन्दर्भे पवनकल्याणमहोदयस्य अभिनवकृष्णदेवराय इति प्रशस्तिं वयं दातुम् उत्सुकाः। यथा कृष्णदेवरायः विजयनगरमध्ये सर्वसनातनधर्मस्य प्रतिष्ठां कृतवान्, व्यासराज अनुग्रहेण कृष्णदेवरायः यथा आदर्शराज्यं कृतवान् तथा अस्माकम् अभिनव कृष्णदेवराय महोदयः, पवनकल्याणमहोदयः अस्माकं देशे सनातनधर्मरक्षणार्थं विशेषरूपेण यशस्वी भूयात् इति प्रार्थनां कृत्वा इदानीमेव सः कोटिगीतालेखनयज्ञस्य दीक्षामपि स्वीकृतवान्। सोऽपि भगवद्गीतालेखनयज्ञे पात्रं स्वीकृतवान्। ये भगवद्गीतालेखनयज्ञे पात्रं स्वीकृतवन्तः तेषां मनसः अभीष्टं सर्वदा फलति। अतः पवनकल्याणमहोदयस्यापि मनसः सङ्कल्पः परिपूर्णः भवतु, गीताचार्य अनुग्रहः विशेषरूपेण भवतु इति आशास्य इदानीं तेषाम् अभिनवकृष्णदेवराय इति प्रशस्तिं वयं श्रीकृष्णानुग्रहरूपेण ददामः। ಶ್ರೀಕೃಷ್ಣ ಮುಖ್ಯಪ್ರಾಣದೇವರ ದಿವ್ಯ ಸನ್ನಿಧಾನಕ್ಕೆ ಆಗಮಿಸಿದಂತಹ ಆಂಧ್ರ ಪ್ರದೇಶದ ಅತ್ಯಂತ ಜನಪ್ರಿಯ ಉಪಮುಖ್ಯಮಂತ್ರಿಗಳಾದಂತಹ ಸನ್ಮಾನ್ಯ ಪವನ್ ಕಲ್ಯಾಣ್ ಅವರ ಸಾಧನೆಯನ್ನು ಗುರುತಿಸಿ ಪರಮಪೂಜ್ಯ ಶ್ರೀಪಾದಂಗಳವರು ಬೃಹತ್ ಗೀತೋತ್ಸವದ
ಈ ಪರ್ವ ಸಂದರ್ಭದಲ್ಲಿ ಕೃಷ್ಣನ ಅನುಗ್ರಹ ರೂಪವಾದ ಸನ್ಮಾನವನ್ನು ನಡೆಸ್ತಾ ಇದ್ದಾರೆ. ಸನ್ಮಾನ್ಯ ಪವನ್ ಕಲ್ಯಾಣ್ ಅವರಿಗೆ ಪರಮ ಪೂಜ್ಯ ಶ್ರೀಪಾದರಿಂದ ಸನ್ಮಾನದ ಕಾರ್ಯಕ್ರಮ. ಆಂಧ್ರ ಪ್ರದೇಶದಲ್ಲಿ ಅತ್ಯಂತ ಗ್ರಾಮೀಣ ಪರಿಸರದಲ್ಲಿ ಹಿಂದೂ ಧರ್ಮ ಸನಾತನ ಧರ್ಮದ ಸಂರಕ್ಷಣೆಗಾಗಿ ಕಟಿಬದ್ಧರಾಗಿ ನಿಸ್ವಾರ್ಥವಾಗಿ ಹಗಲು ರಾತ್ರಿ ಶ್ರಮಿಸ್ತಾ ಇರುವಂತಹ ಆಂಧ್ರ ಪ್ರದೇಶದ ಅತ್ಯಂತ ಜನಪ್ರಿಯ ಉಪಮುಖ್ಯಮಂತ್ರಿಗಳಾದಂತಹ ಸನ್ಮಾನ್ಯ ಪವನ್ ಕಲ್ಯಾಣ್ ಅವರ ಸಾಧನೆಯನ್ನ ಗುರುತಿಸಿ ಪರಮ ಪೂಜ್ಯ ಶ್ರೀಪಾದಂಗಳವರು ಬೃಹತ್ ಗೀತೋತ್ಸವದ ಮಂಗಳೋತ್ಸವದ ಈ ಪರ್ವ ಸಂದರ್ಭದಲ್ಲಿ ವಿಶಿಷ್ಟವಾದ ಸನ್ಮಾನವನ್ನ ಮಾಡಿ ಅನುಗ್ರಹಿಸ್ತಾ ಇದ್ದಾರೆ. ಸಂಭವಾಮಿ ಯುಗೇ ಯುಗೇ, ಸಂಭವಾಮಿ ಯುಗೇ ಯುಗೇ. ಆಂಧ್ರ ಪ್ರದೇಶದ ಗಡಿಭಾಗದಲ್ಲಿ ಹಳ್ಳಿಗಳಲ್ಲಿ ಸನಾತನ ಧರ್ಮದ ಸಂರಕ್ಷಣೆಯನ್ನ